तद्श्रुत्वा महाराज कैकेय्या दारुणं वचः चिन्तामपि समापेदे मुहूर्तं प्रददाप च। किं नु मे यदि वा स्वप्नः चित्तमोहो विवा मम अनुभूतोपसर्गो वा मानसो व्यापुभद्रवः। इदिं सञ्चिन्त्य तद्राजा नाद्यगच्छत् तदा सुखम्। प्रतिलभ्य तदसज्ञां कैकेयी वाक्यताडितः विदितो विक्लबश्चैव व्याघ्रीं दृष्ट्वा यथा मृगः। असंवृधायामासीनो जगत्यां दीर्घमुच्चसन् मण्डले पन्नगोरुद्धो मन्त्रैरिव महाविशः। अहो दिगिदिसामर्शो वाचमुक्त्वा नराधिपः मोहमावेदिवान् भूयः शोको वहत चेतनः। चिरेण तु नृपः संज्ञां प्रतिलभ्य सुदुःखितः कैकेयीमब्रवीत् क्रुद्धः प्रदहन्निव चक्षुषा। नृशंसे दुष्टचारित्रे कुलस्यास्य विनाशिनी किं कृतं तव रामेण पापे पापं मयापि वा। सदा ते जननी तुल्यां वृत्तिं वहति राघवः तस्यैव त्वमनर्थाय किं निमित्तमिहोद्यताम्। त्वं मयात्मविनाशार्थं भवनं संप्रवेशित अविज्ञान नृपसुत व्याळे तीक्ष्णविषायधा। जीवलोको यदा सर्वो रामस्याह गुणस्तवम् अपराधं कमुद्दिश्य त्यक्ष्यामीष्टमहं सुतम्। कौसल्यां वा सुमित्रां वा त्यजेयमपि वा श्रियं जीवितं वात्मनो रामं न त्वेव पितृवत्सलम्। परा भवति मे प्रीतिः दृष्ट्वा तनयमग्रजम् अपश्यदस्तु मे रामं नष्टं भवति चेतनम्। इष्टे लोको विना सूर्यं सस्यं वा सलिलं विना न तु रामं विना देहे तिष्ठेतु मम जीवितम्। तदलं त्यज्यदामेश निश्चय पापनिश्चये अपि ते चरणौ मूर्ध्ना सृशामीश प्रसीद मे। किमिदं चिन्तितं पापे त्वया परमदारुणम्। अध जिज्ञाससे मां त्वं भरतस्य प्रिया प्रिये अस्तु यत्तत्त्वया पूर्वं व्याहृतं राघवं प्रति। समे ज्येष्ठः सुतः श्रीमान् धर्मज्येष्ठ इतीव मे तत्त्वया प्रियवादिन्या सेवार्थं कथितं भवेत्।
तच्छ्रुत्वा शोकसन्दप्ता सन्दापयसि मां वृषम् आविष्टासि गृहं शून्यं सातुं परवशं गता। इक्ष्वाकूणां कुले देवी सम्प्राप्तः सुमहानयम् अनयोनय सम्पन्ने यत्र ते विकृता मतिः। न हि किञ्चिदयुक्तं वा विप्रियं वा पुरा मम अकरोस्त्वं विशालाक्षि तेन न श्रद्धधाम्यहम्। ननु ते राघवस्तुल्यो भरतेन महात्मना बहुशो हि स्म बालेतुं कथाः कथयसे मम। तस्य धर्मात्मनो देवि वने वासं यशस्विनः कथं रोजयसे भीरु 9 वर्षाणि 5 च। अत्यर्थं सुकुमारस्य तस्य धर्मे धृतात्मनः कथं रोजयसे वासम् अरण्ये वृषदारुणे। रोजयस्यभिरामस्य रामस्य शुभदर्शने तव शुश्रूषमाणस्य किमर्थं विप्रवासनम्। रामो हि भरदात् भूयः तव शुश्रूषते सदा विशेषं त्वयि तस्मात् भरतस्य न लक्षये। शुश्रूषां गौरवं चैव प्रमाणं वचनक्रियां कस्ते भूयस्तरं कुर्यात् अन्यत्र मनुजर्षभात्। बहूनां स्त्रीसहस्राणां बहूनां चोपजीविनां परिवादो बवादो वा राघवेनोपपद्यते। सान्द्वयन् सर्वभूतानि रामः शुद्धेन चेदसा गृह्णाति मनुजव्याघ्रः प्रियैर्विषयवासिनः। सत्येन लोकान् जयति दीनान् दानेन राघवः गुरून् शुश्रूषया वीरो धनुषा युधिशात्रवान्। सत्यं दानं तपस्त्यागो मित्रदाशौचमार्जवम् विद्या च गुरुशुश्रूषा ध्रुवान्नीतानि राघवे। तस्मिन्नार्जवसम्पन्ने देवि देवोपमे कथं पावमाशंससे रामे महर्षि समतेजसि। न स्मर्याम्यप्रियं वाक्यं लोकस्य प्रियवादिनः स कथं त्वत्कृते रामं वक्ष्यामि प्रियमप्रियम्। क्षमा यस्मिंस्तपस्त्यागः सत्यं धर्म कृतज्ञता अविहिंसा च भूतानां तमृते का गतिर्मम। मम वृद्धस्य कैकेयी गदां दस्य तपस्विनः दीनं लालप्यमानस्य कारुण्यं कर्तुमर्हसि। पृथिव्यां सागरान्तायां यत्किञ्चिदधिगम्यते तत्सर्वं तव दास्यामि
मा च त्वामन्युराविशेत्। अञ्जलिं कुर्मि कैकेयी पादौ चाभिस्पृशामि ते शरणं भव रामस्य मा धर्मो मामिह स्पृशेत्। इति दुःखाभिसन्तप्तं विलवन्दमचेदनं खूर्णमानं महाराजं शोकेन समविप्लुतम्। पारं शोकार्णवस्याशु प्रार्थयन्तं पुनः पुनः प्रत्युवाचाध कैकेयी रौद्रतरं वचः। यदि दत्त्वा वरौ राजन् पुनः प्रत्युनुतप्यसे धार्मिकत्वं कथं वीर पृथिव्यां कथयिष्यसि। यदा समेता बहवः त्वया राजर्षयः सह कथयिष्यन्ति धर्मज्ञः तत्र किं प्रतिवक्ष्यसि। यस्या प्रयत्ने जीवामि या च मामभ्यपालयत् तस्या कृदा मया मिथ्या कैकेय्या इति वक्ष्यसि। किल्बिषत्वं नरेन्द्राणां करिष्यसि नराधिप यो दत्त्वा वरमद्यैव पुनरन्यानि भाषसे। शैब्यः शेनकबोधीये स्वमांसं पक्षिणे ददौ अलर्कश्चक्षुषी दत्त्वा जगाम गतिमुत्तमाम्। सागरः समयं कृत्वा न वेलामधिवर्तते समयं मानृतं कार्षि पूर्वं वृत्तमनुस्मरन्। सत्यं धर्मं परित्यज्य रामं राज्याभिषिच्य च सह कौसल्यया नित्यं रन्तुमिच्छसि दुर्मते। भवत्वधर्मो धर्मो वा सत्यं वा यदि वानृतं यत्त्वया संश्रुतं मह्यं तस्य नास्ति व्यतिक्रमः। अहं हि विषमद्यैव पीत्वा बहुतवाग्रतः पश्यतस्ते मरिष्यामि रामो यद्यभिषिच्यते। एकाहमपि पश्येयं यद्यहं राममादरम् अञ्जलिं प्रतिगृह्णन्ति श्रेयो ननु मृतिर्मम। भरतेनात्मना चाहं शपेते मनुजाधिप यथा नान्येन तुष्येयम् अमृते रामविवासनात्। एतावदुक्त्वा वचनं कैकेयी विररामः विलपन्दं च राजानं न प्रतिव्याजहार सा। श्रुत्वा तु राजा कैकेय्या वृत्तं परमदारुणं रामस्य च वने वासम् ऐश्वर्यं भरतस्य च। नाभ्यभाषत कैकेयी मुहूर्तं व्याकुलेन्द्रियः प्रैक्ष्यतानिमिषो देवीं प्रियमाप्रियवादिनीम्। तां हि वज्रसमां वाचं
आकर्ण्य हृदया प्रियां दुःखशोकमयीं श्रुत्वा राजा न सुखितोऽभवत्। स देव्या व्यवसायं च घोरं च शबदं कृतं ध्यात्वा रामेदि निःश्वस्य छिन्नस्तरुरिवापतत्। नष्टचित्तो यथोन्मत्तो विपरीतो यदातुरः कृततेजा यथा सर्पो बभूव जगदीपतिः। दीनया तु गिरा राजा इति होवाच कैकेयीम्। अनर्थमिममर्थाभं केन त्वमुपदर्शित भूतोपगतचित्तेव ब्रुवन्ति त्वं न लज्जसे। शीलव्यसनमेतत्ते नाभिजानाम्यहं पुरा बालायास्तत्विदानीं ते लक्षये विपरीतवत्। कुतो वा ते भयं जातं या त्वमेवं विडम्बरं राष्ट्रे भरतमासीनं वृणीषे राघवं वने। विरमयितेन भावेन त्वमेतेनानृतेन वा यदि भर्तुः प्रियं कार्यं लोकस्य भरतस्य च। नृशंसे पापसङ्कल्पे क्षुद्रे दुष्कृतकारिणि किं नु दुःखमळिगं वा मयि रामे च पश्यसि। न कथं चिद्हृदे रामात् भरतो राज्यमवासेत् रामादभिहितं मन्ये धर्मदो बलवत्तरम्। कथं द्रक्ष्यामि रामस्य वनं गच्छेदि भाषिते मुखवर्णं विवर्णं तं यथैवेन्दुमुपप्लुतम्। तां हि मे सुहृदां बुद्धिं सुहृद्भिः सह निस्थितां कथं द्रक्ष्याम्यपावृत्तां परैरिव हतां च मूम्। किं मा वक्ष्यन्ति राजानो नानादिग्भ्यसमागताः बालो वदायमैक्ष्वाक चिरं राज्यमकारयत्। यदा तु बहवो वृद्धा गुणवन्तो बहुश्रुताः परिप्रक्ष्यन्ति काकुत्स्थं भक्ष्यामि किमहं तदा। कैकेय्या क्लिश्यमानेन रामः प्रव्राजितो मया यदि सत्यं ब्रवीम्येत तदसत्यं भविष्यति। किं मा वक्ष्यति कौसल्या राघवे वनमास्तिदे किं चैनां प्रति वक्ष्यामि कृत्वा विप्रियमीदृशम्। यदा यदा हि कौसल्या दासीवच्च सखीवच भार्यावद्भगिनीवच्च मातृवचोपतिष्ठति। सततं प्रियकामा मे प्रियपुत्रा प्रियं वद न मया सत्कृता देवी सत्कारार्हा कृते तव।
इदानीं तत्तवदीमां यन्मया सुहृदं त्वयि अबध्यव्यञ्जनो वेदं भुक्तमन्नविवातुरम् विप्रकारं च रामस्य सम्प्रयाणं वनस्य च सुमित्रा प्रेक्ष्य वैभीदा कथं मे विश्वसिष्यति कृपणं वद वैदेही श्रोष्यति द्वयमप्रियं मां च पञ्चत्वमापन्नं रामं च वनमाश्रितम् वैदेही वद मे प्राणान् शोचं दीक्षभयिष्यति हीना हिमवतः पार्श्वे किन्नरेणेव किन्नरी न हि राममहं दृष्ट्वा प्रवसन्तं महावने चिरं जीवितुमाशंसे रुदन्तीं चापि मैथिलीम् सा नूनं विधवा राज्यं सपुत्रा कारयिष्यसि रामे प्रव्राजिते देवि नाहं जीवितुमुत्सहे सदीं त्वामहमत्यन्तं व्यवस्याम्यसदीं सतीं रूपिणीं विषसंयुक्तां पीत्वेव मदिरानरकम् अनिर्तैर्वद मां सान्द्वैः सान्द्वयन्ति स्म भाषसे गीतशब्देन संरुध्य लुब्धो मृगविभावधिः अनार्य इति मामद्याः पुत्रविक्रायिगं ध्रुवं धिक्करिष्यन्ति रध्यासु सुराभं ब्राह्मणं यथा अहो दुःखमहो कृच्छ्रं यत्र वाचक्षमे तव दुःखमेवं विधं प्राप्तं पुरा कृतमिवाशुभम् चिरं खलु मया पावे त्वं पावेनाविरक्षितः अज्ञानदुपसम्पन्ना रज्जुरुद्बन्धिनी यथा रममाणस्त्वया सार्धं मृत्युं त्वां नाभिलक्षये बालो रहसि हस्तेन कृष्णसर्पमिवास्पृशम् तं तु मां जीवलोकोऽयं नूनमाक्रोष्टुमर्हति मया ह्यपितृगः पुत्र समहात्मा दुरात्मनाम् बालिशोभदकामात्मा राजा दशरथो वृषं स्त्रीकृतेय प्रियं पुत्रं वनं प्रस्तावयिष्यति व्रतैश्च ब्रह्मचर्यश्च गुरुभिश्चोपकर्षितः भोगकाले महकृत्स्रं पुनरेव प्रपल्स्यते नालं द्वितीयं वचनं पुत्रो मां प्रतिभाषितुं सवनं प्रव्रजेत्युक्तो बाढमित्येव वक्ष्यति यदि मे राघव कुर्यात् वनं गच्छेदि चोदितः प्रतिकूलं प्रियं मे स्यात् न तु वल्सः करिष्यति शुद्धभावो हि भावं मे न तु ज्ञास्यति राघवः सवनं प्रव्रजेद्युक्तो बाढमित्येव वक्ष्यति
राघवे हि वनं प्राप्ते सर्वलोकस्य धिक्कृतं मृत्युरक्षमणीयं मां न हिक्ष्यति यमक्षयम् मृते मयि गते रामे वनं मनुजपुङ्गवे इष्टे मम जने शेषे किं पापं प्रतिपल्स्यसे कौसल्यामां च रामं च पुत्रौ च यदि हास्यति दुःखान्यसहदी देवी मामेवानुमरिष्यति कौसल्यां च सुमित्रां च मां च पुत्रैः स्त्रीभिः सह प्रक्षिप्य नरके सात्वं कैकेयी सुखिदा भव मया रामेण च त्यक्तं शाश्वतं सत्कृतं गुणैः इक्ष्वाकुकुलमक्षोभिम् आकुलं पालयिष्यसि प्रियं चेद्भरतस्यैत् रामप्रव्राजनं भवेत् मास्म मे भरत कार्षीरेतकृत्यं गतायुषः हन्दानादे ममामित्रे सकामा भव कैकेयी मृते मयि गते रामे वनं पुरुषपुङ्गवे सेदानीं विधवा राज्यं सपुत्रा कारयिष्यसि त्वं राजपुत्री वादेन नवसेर्मम वेश्मनि अकीर्तिश्चादुलां लोके ध्रुवः परिभवश्च मे सर्वभूतेषु चावज्ञा यथा पापकृतस्तथा कथं धैर्यविभूत्या गजाश्वैश्च मुहुर्मुहुः पद्भ्यां रामो महारण्ये सोमे विचरिष्यति यस्य त्वाहारसमये सूदाकुण्डलधारिणः अहं पूर्वापजन्ते स्म प्रशस्तं पानभोजनम् स कथं नु कषायाणि तिक्तानि कटुकानि च भक्षयन् वन्यमाहारम् सुतो मे वर्तयिष्यति महार्हावस्त्रसंवीतो भूत्वा चिरसुघोषितः काषाय परिधानस्तु कथं भूमौ निवल्स्यति कस्यैतद्दारुणं वाक्यम् एवं विधमचिन्तितं रामस्यारण्यगमनं भरतस्याभिषेचनम् दिगस्तु योषितो नाम षडाः स्वार्थपरायणाः न ब्रवीमि स्त्रिया सर्वा भरतस्यैव मातरम् अनर्थभावेऽर्थपरे नृशंसे ममानुतापाय निविष्टभावे किमप्रियं पश्यसि मन्निमित्तं हितानुकारिन्न दाविरामि परित्यजेयुपितरो हि पुत्रान् भार्याः पदींश्चाभिकृतानुरागाः कृष्णं हि सर्वं कुबिदं जगस्यात् दृष्ट्वैव रामं व्यसने निमग्नम्
अहं पुनर्देवकुमाररूपम् अलङ्कृतं तु सुदमाव्रजन्तम् नन्दामि पश्यन्नभिदर्शनेन भवामि दृष्ट्वा च पुनर्युवेव विना हि सूर्येण भवेत् प्रवृत्तिः अवर्षदा वज्रधरेण वापि रामं तु गच्छन्दमिदः समीक्ष्य जीवेन्न कश्चित् त्वदि चेतनामि विनाशकामामहिदाममित्रम् आवासयन् वृत्तिविवात्मनस्त्वां चिरं वदाङ्गेन धृता हि सर्पे महाविशातेन हतोऽस्मि मोहात् मया तु रामेण स लक्ष्मणेन दशास्तु हीनो भरतः सह त्वया पुरं च राष्ट्रं च निहत्य बान्धवान् ममाहितानां च भवाभिहर्षिणी नृशंसवृत्ते व्यसनप्रहारिणी प्रसह्य वाक्यं यदि हाद्य भाषसे न नामते केन मुखात् पदं ध्यतो शीर्यमाणा दशना सहस्रधा न किञ्चिदाहिदमप्रियं वजो न वेत्ति राम परुषाणि भाषितुं कथं नु रामेह्यभिरामवादिनी ब्रवीषि दोषान् गुणनित्यसम्मते प्रधाम्य वा प्रज्वल वा प्रणश्य वा सहस्रशो वा स्फुटिदामकीं व्रज न ते करिष्यामि वजसु दारुणम् ममाहितं के गय राजपांसनि शुरूपमां नित्यमसत्प्रियं वदां प्रदुष्टभावां सुकुलोपघादिनीं न जीवतीं त्वां विषहे मनोरमां दिदक्षमाणां हृदयं सबन्धनम् न जीवितं मेस्ति कुतः पुनः सुखं विनात्मदेनात्मवदः कुतो रतिः ममाहितं देवि न कर्तुमर्हसि स्पृशामि पादावपि ते प्रसीद मे स भूमिपालो विलवन्ननादवत् स्त्रिया गृहीतो ह्रियदेदि मात्रया पपाददेव्याश्चरणौ प्रसारिताः उभाव संस्पृश्य यदातुरस्तथा